ராம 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 ராம. ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 35th sargam. Here sage Srimad Valmiki says about in this Sundarakanda Parayanam, when the Hanuman met Sita Devi, at that time Sita Devi, to show some proof that you are the messenger of Sri Ramachandra Murthy, for that you have to say the physical structure and characters of Sri Ramachandra Murthy and Lakshmana Swami. Like that you have to say. This is the Sita Devi's requirement with Hanuman. So here Srimad Valmiki, in this brief description, in this about the structure and character of Sri Rama Lakshmanas, their physical appearance and their characters, given by explaining by Hanuman to Sita Devi, around 90 slokams here. All are requested to pray for your family and for the universe for a good health and wealth. पंचत्रिंशः सर्गः श्रीरामलक्ष्मणयो अङ्गनिरूपणम्. तां तु रामगतां श्रुत्वा वैदेही वानरषभात् उवाच वसनं सान्त्वमितं मधुरया किराः. क्व ते रामने संसर्गः गतं जानासि लक्ष्मणम्. वानराणां धराणां च कदमाशिद् सदा गमः. यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानरः. दानि भूयः समासश्व न मां सोगश्रमाविशेत्. कीतृशं दश्य संसृतां रूपं नामस्य कीतृशं कदमूर्गतं बाहु लक्ष्मणस्य चचंस मे. एवमुक्तस्तु वैदेह्या हनुमान् भवनात्मजः. ततो रामं यथा तत्त्वमाज्ञाभूचक्रमे. जानन्ति पददिष्ट्या मां वैदेही परिभृच्छसि. बर्दुः कमलपत्राक्षि संस्थानं लक्ष्मणस्य च. यानि रामस्य सिग्नानि लक्ष्मणस्य च यानि वैः. लक्षितानि विशालाक्षि लददः शृणुदानि मे. रामकमलपत्राक्ष सर्वसध्वमनोहरः. रूपदाक्षिण्यसम्पन्नः प्रसीदो जनकात्मजे. तेजसा आदित्यशङ्कास क्षमया पृथिवी समः. बृहस्पति समो पुत्या यशचा वासवो भमः. रक्षिता जीवलोकस्य स्वजनस्य च रक्षिताः. रक्षिता स्वस्य वृद्धस्य धर्मस्य च परन्दभः. रामो भामिनी लोके अस्मिन् चतुर्ण्यञ्जः रक्षिताः. मर्यादानं च लोकस्य गर्दाकारयिता ससः. अर्चिष्मान् अर्चितो नित्यं ब्रह्मचर्यव्रते स्थितः. साधूनाम् उपकारं च प्रचारज्ञः कर्मणाम्. राजविद्याविनीतश्च ब्राह्मणानामुपासिताः. कृतवाञ्छीलसम्पन्नो विनीतश्च परन्दवः. यजुर्वेदः विनीतश्च वेदविद्भिः सुपूजितः. तन्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः. विपुलांसो महाबाहु कम्बुग्रीवशुबाणनः. कूडजद्रुः सुताम्राक्षो रामो देवी जनैः शुदः.
दुन्दुभिश्वन निर्घोष स्निग्धवर्णप्रतावान् समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः त्रिस्त्रः स्त्रीपरिसंव त्रिशम्मस्त्रिधीसी सोन्नतः त्रितांसोः त्रिषु च स्निग्धोः गम्भीरस्त्रिषु निद्यशः त्रिवलीमांस् त्रियवनदश चतुर्भङ्ग्याज त्रिदिशवान् चतुष्कला चतुर्लेख चतुर्गुच्छि चतुर्श्रमः चतुर्दश समद्वन्व चतुर्दंश चतुर्गतिः महोष्टहनुनामस्य पञ्चसिग्नो अष्टवंशवान् दशमत्मो दशबृहत् त्रिभिर्व्यातो द्विषग्लवान् शुठुन्नातो नवदुन्नुस्त्रुभिः व्याप्नोति राघवः सत्यधर्मपरः श्रीमान् सङ्ग्रहान् ग्रहे रथः देशकालविभागज्ञा सर्वलोकप्रियं वदः भ्राता च दश्य त्वयि मात्रः सौमित्रीरपराजितः अनुरागेण रूपेण गुणचैव तथाविधः दावुभौ नरशार्दूवौ त्वदर्शनसमुद्घोषौ विसिन्वन्तौ महीं कृत्नाः भस्मामिरभिसङ्गतौ त्वामेव मार्गमाणौ तौ विशरन्तौ वसुन्धरां ददर्श मृन्वादिं पूर्वजेनो वरोभिदाम् रुभ्यमूकस्य पृष्ठे तु महुपातकः शङ्कुले प्रादुर्भयार्धामाशिनं सुग्रीवं प्रियदर्शनम् वयं तु हरिराजं तं सुग्रीवं सत्यसङ्गरं परिचार्य स्महे राज्यात् पूर्वजेनो वरोभितं तदस्तौ शिरवसनौ तनुप्रवरभाणिमौ ऋष्यमुखस्य शैलस्य रम्यं देशमुपागतौ शतौ दृष्ट्वाः नरव्याक्रौ तन्वितौ वानरषभः अभिप्लुतो क्रेस्तस्य शिखरं भयमोहितः तदर्शे शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः दयो समीपं मामेव प्रेक्षायमास सद्वरं दावहं पुरुषव्याघ्रौ सुग्रीववसनात् प्रभुः रूपलक्षणसंसन्दौ कृताञ्जविरुपस्थितः दौ परिञ्जादद्वार्धौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य दम्देशं प्राभिदौ पुरुषशवौ निवेदितौ च द्वन्द्वेन सुग्रीवाय महात्मने दयोरन्योद्यो संलाभात् पृशं प्रतीरजायत दद्रस्तौ प्रीतिसम्पन्नौ ह्रीश्वरनरेश्वरौ परस्पराकृताश्वासौ गदया पूर्ववृन्तयाः ततं ततः सान्त्यवायमाया सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेदोर्लानिना प्रार्त्रा निरस्तमुरुतेजसाः तदशद्वानरं देहं सोऽहं रामक्यालिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय निवेदयत् दश्यद्वा वानरेन्द्रस्तु लक्ष्मणेन हृदं वशः तथा सुनिष्प्रबोध्यं गृहन्ग्रस्त इवाप्सुमान् तदस्वद्वदोक्कात्रशोभिनी रक्षसा ह्रियमाणय्यः याद्याभरणजालानि पादिदानि महीदले दानि सर्वाणि रामाय आनीय हरियूदबाः सन्तुष्टाः दर्शयामासुं गतिं दुनविदुस्तवः दानि रामाय दत्तानि मयैव बहुधानि च स्वनवन्द्यकीर्णानि तस्मिन् विगतसेदसि दान्यङ्गे दर्शनीयानि कृत्वा बहुविधं तवः देनदेव प्रकाशेन देवेन परिदेविदं पश्यदस्तानि रुददश्याम्बुनोः पुनः पुनः प्रादीपयन् दाशरथेस्तानि सोगास्हुताशनं सहितं च शिरं देन दुःखार्धेन महात्मनः
मयापि विविधैर्वाग्यैः कृच्छ्रादाभि पुनः दानि दृष्ट्वा महार्हाणि दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्री सुग्रीवं सन्ध्यलेचयत् शतवादनसाधार्ये राघवः परितप्यते महदा झदो नित्यमग्निनेवाप्निपर्वतः त्वत्कृते धमनित्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानमग्न्यन्नकारमिग्नयः दवा दर्शनशोकेन राघवः परिसाल्यते महता भूमिकम्पेन महानिवसिलोचयः काननानि सुरम्याणि नदीः प्रश्रणानि च सरन्नरदिमाप्नोति द्वामशयन् नृपात्मजे षद्वामनुजार्धूल क्षिप्रं प्राप्यस्तु राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामशुग्रीवाौ भावा गुरुतं ददाः समयं वालिनं हन्तुं दवस्सान्वेषणं प्रदिः ततस्ताभ्यां कुमाराभ्यां वीराभ्यां च हरीश्वरः किष्किन्धां समुपागम्य वालीयुति निपातितः ददो निहत्यतरसा रामो वालिनमाहवे सर्वर्ष हरिशङ्कानां सुग्रीवमघरोद्भतिं रामशुग्रीवयोरोग्यं देव्येवं समाजेत हनुमन्तं क्षमां विद्धिः दयोर्दूतमिहापदं स्वराज्यं प्राप्य सुग्रीव समानीय हरीश्वरान् त्वदर्थं प्रेयमाणास दिशोः दशा महाभवान् आतिष्ठा वानरेन्द्रेण हरवच्च महोर्षदा अद्रिराजप्रतीकाशा शर्वदः प्रस्थितामहीर् तदस्तु मार्गणास्ते सुग्रीववचनानुकाः शरन्ति वसुधां कृत्स्नां वयमन्ये च वानरः अङ्गदो नाम लक्ष्मीवान् वालिसीनुर्महाबलः प्रसिद्धोः कविशार्दूनस्तिभागबलसंवृतः देशां नो विप्रनष्टानं विन्द्ये पर्वतसद्दमे पृशं सोगबरीदान महोराद्रगणागता देवयं कार्यनैराच्यात् कालस्यादिक्रमेण च भया च कविराजस्य प्राणान्यक्स्तुं व्यवस्थितः विचिन्त्यवनदुर्गाणि गिरिप्रश्वर्णानि च अनाशाध्यपदं देव्या प्राणायं स्तुः व्यवस्थिता ततस्तस्य गिरेर्मूर्ति वयं प्रायम् उपाश्महे दृष्ट्वा प्रायो अभविष्टोंचो शर्वान् वानरभुङ्गवन् ब्रोंचो शोकार्णवे मग्नः पर्यदेवयद तङ्गतः दवनाशं च वैदेही वालिना च तदागतं प्रायोपविन्दाहृतं मरणं च जडायुषः देशां न स्वामी सन्देशान् निरासनं मुषीददां कार्यदेहादिदाः शकुनिर्वीर्यवान् महान् कृत्राजस्य सोदर्य सम्बाधिर्नाम कृत्राड् श्रुत्वा पराद्रुवदं गोपदिदं वसनमप्रवित् यवीयान् केन मे प्रादा अधः ग्वजने निबादितः एतदाज्ञतुमिच्छामि भवद्भिर्वानरोद्धमा अंगदो अगदयद्दश्य जनस्थाने महद्वदं रक्षसा भीमरूपेण द्वामुत्तिष्ठे यदा यदं जडायुषो वतं श्रुत्वाः दुगिदः शो अरुणात्मजः द्वाशत्यं च वरारोहे वसन्तीं रावणालये दश्यतद्वशनं श्रुत्वा सम्पादे प्रतिवर्धनम् अंगदप्रमुखा सर्वे ततः संस्थिताः वयं विद्यानुद्धाय सम्प्राप्त सागरशान्तमुद्धरं त्वच्चन्दरोः सन्तुष्टाः प्लवङ्गमा अंगदप्रमुखा सर्वे वेलोपान्तमुपस्थिता चिन्तां जग्मुः पिनर्पेदा स्वदर्शनः समुत्सुकागः अताहं हरिशन्यस्य सागरं प्रेषसीदनः विभूतोऽय भयं तीव्रं योजनानां शतं प्लुतः लङ्काशापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणच्च मया तृष्टस्त्वं शक्षोकपीडिता
ஏதந்தே மர்வவாக்ஞானம் யதா விருத்தமநிந்திதே அபிபாஷஸ்வ மாம் தேவி தூதோதாசரதோகம் தம்மா நாம கிருதோத்யகம் நிவர்திமிக்தேகம் சுக்ரீவ சசிவம் தேவி புத்யஸ்தவ பவனாத்மஜம் குசலீதவ காகுஸ்த சர்வசஸ்ரபிரதாம்பரः குரோரோதனே யுக்தாः லக்ஷ்மண சுபலக்ஷணः தஷ்ய வீரியவதோ தேவி பர்துஸ்தவ ஹிதே தரதே அகமேகஸ்து சம்பிராப்த சுக்ரீவ வசனாதிக மயேயமதாசேன சரதா காமரூபிணாः தட்சிணாதிகனுக்ரந்த त्वन्मार्गविचय्यना निषिद्याहं हरिसञ्ज्ञानं द्वद्दाशमनुसोदरा अपनेष्यामि सन्तापं दवादिगमनसन्दनात् दिष्ट्या हि मम न व्यर्थं देवी सागरलङ्कनं प्राप्यानुनहं दृष्ट्याः द्वद्दन्तनं यशः राघवच्च महावीर्य क्षिप्रं द्वामभिवद्यते समित्रबान्धवं हद्वा रावणं राक्षसादिपं माल्यवान् नाम वैदेही किरीनामुत्तमो गिरिः तदो अभ्यगच्छत् गोकर्णं भर्वदं केसरी हरिः ससद्धेवर्षिः तिष्ठः पिता मम महागविः तीर्थे नदीपते पुण्ये संवसादनमुद्धरं दश्याहं हरिणक्षेत्रे जातो वादेन मैथिली हनुमानिधि विज्ञान लोकेश्वनेके कर्मणा विश्वासद्धं तु वैदेही पद्धृद्धा मया गुणः अशिराद्रहो देवी द्वामितो नैदानके एवं विश्वासिता सीता हेतुभिः सोगगर्षिताः उपपन्नैरमिञ्चानैर्धूतं दमवगच्छति अतुलं च कदा हर्षं प्रहर्षेण च जानकी नेत्राभ्यं वक्रवश्याम्यां मुवोचनन्दरं जलं चारुदद्वदनं दश्यास्त्रां द्रक्लाद्यते देक्षणम् अशोभदविशालाक्ष्या राहुमुक्तैरोडराट् हनुमन्तं गविं व्यक्तं मन्यते नान्यते दिशा अतो वास हनुमां सुमुद्दारं प्रियदर्शना येदन्ते सर्वमुग्धानां समाश्वाहिति मैथिली किं करोमि गतं वा दे रोषते प्रदियाम्यहं हदे असुरे संयति संवसादने कविप्रवीरेण महर्षिस्वोदनात् ततो अस्मि वायुप्रभोवो हि मैथिली प्रभुवास्दत्प्रतिमच्च वानरः इति श्रीमद्रामायणे सुन्दरकाण्डे 35 सर्गः। राम राम जय राजा राम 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 जय सीताराम राम राम जय राजा राम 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 जय सीताराम। Thus Srimad Valmiki Ramayanam Sundarakandam. Today this is completed. This continues. Jai Anjaneya Swami ki Jai.